अस्मद्गुरुभ्यो नमः अस्मत्परमगुरुभ्यो नमः अस्मत्सर्वगुरुभ्यो नमः श्रीमते रामानुजाय नमः अस्मद्गुरुपरम्परायै नमो नमः। रमणीयदर्शनं मन्दहासरुचिराननाम्बुजं पूजितं सुरनरोत्तमैर्मुदा धर्मनन्दनमहं विचिन्तये। सर्वज्ञ सर्वविद्ययशेषमहिमा भुवि तं नमामि घनश्यामकविशालात् परतः परम्। मुण्डकोपनिषदि तृतीये मुण्डके प्रथमः खण्डः। तत्र तृतीयो मन्त्रः क्रमप्राप्तः। ज्ञानी भगवद्दर्शनं करोति चेत् भगवत् सारूप्यतामाप्नोति। परमपुरुषस्य परब्रह्मतत्त्वस्य साक्षात्कारं करोति। सः परमया कृपया ज्ञानीभक्तस्य कृते दर्शनं यच्छति। दृष्टः अयं ज्ञानीभक्तः परमपुरुषस्य सारूप्यं स्वरूपतां तत्समानरूपताम् आप्नोति। सः यथा दिव्यप्रकाशभूयिष्ठः तथा यशः भवति। सः यथा दिव्यशरीरः तथा यशः अपि दिव्यशरीरः भवति। सः यथा शङ्खचक्रादिचिह्नः तथा यशः अपि शङ्खचक्रादिचिह्नः भवति। सः यथा सर्वज्ञः भवति तथा एषोऽपि सर्वज्ञः भवति। सः यथा कामं चरति तथा एषोऽपि यथेष्टं यत्र क्वापि यस्मिन् कस्मिन्नपि लोके यदा कदापि चरितुं गमनागमनादिकं कर्तुमपि अर्हो भवति। सारूप्यतां प्राप्नोति। तदिदानीम् उपपादयति अस्मिन् तृतीये मन्त्रे। यदा पश्यते रुक्मवर्णं कर्तारमीशं ब्रह्मयोनिं तदा विद्वान् पुण्यपापे विधूय निरञ्जनः परमं साम्यमुपैति। परमं साम्यमुपैति। परमं श्रेष्ठं साम्यं समानताम् उपैति आप्नोति। परमपुरुषस्य अत्यन्तं समीपे भूत्वा तत्समानलक्षणः एषः भवति। कुतः? यतः अयं निरञ्जनः। अस्माकं साधु निरञ्जनः निर्गतः निर्गतम् अञ्जनं यस्मात् सः निरञ्जनः। अञ्जनं नाम दोषः। ब्लैक् पायिण्ट्स् इति वदन्ति खलु। अञ्जनं दोषादिकं गच्छति चेत् परमपुरुषसमानः एव भवति एषः। सः न भवति तत्समानः भवति। एष एव भगवान् न भवितुमर्हति परन्तु एषः भगवत्समानः भवति। तत्सदृशरूपतां भजते। तत्सदृशगुणगणः एषोऽपि भवति। सः नित्यरूपेणैव तादृशरूपगणः गुणगणः। एषः इदानीं भगवत्साक्षात्कारेण तत्सारूप्यं प्राप्नोति। अतः निरञ्जनः भवति। अञ्जनः निरञ्जनः तदानीमेव भवति यदा च एतदीयपापानि विमुक्तानि भवन्ति। पुण्यपापे विधूय विधूय विशेषेण धवनं कृत्वा यथा अश्वः स्वशरीरकम्पनेन शरीरगतानां सर्वेषां धूलिकणानां
निस्सारणं करोति तथा एतदीय पापानि सर्वाण्यपि निर्गतानि भवन्ति। कदा? यदा एषः विद्वान् भवति तदा। विदज्ञाने यदा परमपुरुषविषयकं भक्तिरूपापन्नं पूर्णं ज्ञानं एतस्मिन् समायाति तदानीमेव एषः विद्वान्। परीक्षादिकं समुत्तीर्य सर्टिफिकेट् प्राप्नोति चेत् तेन सः विद्वान् न भवति। भगवतः परमपुरुषस्य यथार्थं ज्ञानम् अवाप्नोति चेत् प्रेमपूर्वकं भगवद्ज्ञानम् एतस्मिन् विलसितं भवति चेत् एषः विद्वान्। यदा विद्वान् तदानीं पुण्यपापानां विधवनं भवति। पुण्यपापानां सर्वेषामपि पूर्णरूपेण विधूलनम् अभूत् चेत् एषः निरञ्जनः, दोषरहितः। दोषरहितत्वादेव हेतोः यथा परमपुरुषः दोषरहितः तथा एषोऽपि दोषरहितः तत्समानः अभवत्। साम्यं परमसाम्यं प्राप्नोति। यथा सः प्रकाशभूयिष्ठः स्वप्रकाशः तथा एषोऽपि स्वप्रकाशः। एतावत्पर्यन्तम् एतस्मिन् आच्छादनमासीत् प्रकृतिमण्डलस्य पूर्णरूपेण। मोहितः आसीत्, आच्छन्नमासीत् सर्वम्। इदानीम् आच्छादनं दूरम् अपगतं। प्रारब्धकर्मादिकं सर्वमपि अपगतं, सर्वं नष्टम् अनुभूय नाशितं सर्वम्। अतः एषः निरञ्जनः, अतः परमं साम्यमुपैति। एतत् कदा भवति इति चेत् यदा तं पश्यति तदा। द्रष्टुं योग्यो भवति चेदेव सः तं द्रष्टुं शक्नोति, अन्यथा न। पश्यः एव पश्यति, सर्वे न द्रष्टुं शक्नुवन्ति। यः द्रष्टुं योग्यः सः पश्यः, योग्यतापरिपूर्णः, स एव तं पश्यति। कं पश्यति? रुक्मवर्णं। रुक्म इति चेत् सुवर्णं, सुवर्णवर्णं तं पश्यति। हिरण्यश्मश्रुः, हिरण्यकेशाः, आप्रणखात् सर्व एव सुवर्णः, कमनीयविग्रहः। आप्रणखात् नखशिखान्तं स्वर्णविग्रहः सः परमपुरुषः, रुक्मवर्णः। तं रुक्मवर्णं प्रकाशभूयिष्ठं परमात्मानं परमपुरुषं यदा एषः पश्यः पश्यति। सर्वे तु द्रष्टुं न शक्नुवन्ति। ये पश्याः योग्याः, द्रष्टुं योग्याः, ते एव पश्यन्ति। कम्? येनं रुक्मवर्णं कीदृशं तं ब्रह्मयोनिं पुरुषं कर्तारम् ईशं योनिम् आदिकारणं ब्रह्मशब्दवाच्यम् इदं परमपुरुषं ब्रह्म बृहत्वात् ब्रह्मणत्वात् ब्रह्म, बृहत्वात् ब्रह्मणत्वात् ब्रह्म। अत्यन्तं विभुस्वरूपं येनं परमपुरुषम्, आदिकारणभूतं योनिरूपं परमपुरुषं, कर्तारम् अस्य कस्य? अतल वितल सुतल इत्यादि रूपेण विद्यमानस्य, भूलोक भूर्लोक स्वर्लोके इत्यादि रूपेण विद्यमानस्य चतुर्दश भुवन परिमण्डितस्य अस्य अंडकोटि ब्रह्माण्डस्य यः कर्ता तत्तादृशं कर्तारम् येनं ब्रह्म शब्दवाच्यं ईशं केवलं सृष्टिं न करोति, सृष्ट्वा ईशते, नियमनमपि करोति। नियमनमपि केवलं सर्वत्र व्याप्य इत्येव न, प्रत्येकस्मिन्नपि अन्तर्यामिरूपेण स्थित्वापि नियमनं करोति, यच्च अस्माभिः पूर्वमेव अधीतं। तत्तादृशं तं परमपुरुषं तादृशगुणगणमण्डितं तं
यदा योग्यः अयं विद्वान् पश्यति तदा पुण्यपापे विधूय परमं साम्यम् उपैति निरञ्जनो भूत्वा परमपुरुषस्य परमं साम्यं श्रेष्ठं साम्यम् उपैति आप्नोति गुणाष्टकविशिष्टो भवति एषः निरञ्जनः सत्यकामः सत्यसङ्कल्पः एवं रूपेण सः पूर्णरूपेण यत् सङ्कल्पं करोति तत् कर्तुं शक्नोति पूरयति तदीयाः सङ्कल्पाः अपि सत्याः भवन्ति तदीयवचनानि सर्वाण्यपि सार्थकानि भवन्ति एवं रूपेण स्थानम् अधिगच्छति एषः विद्वान् इति परमसाम्यतां परमपुरुषस्य उपपादयति इयं श्रुतिः तदत्र सुबोधिनी भाष्यं श्रीचरणानां गोपालानन्दस्वामिनाम् उक्तम् अस्य महिमानमिति पूर्वं प्रोक्तं खलु वीतशोको भवति एषः अस्य महिमानं ज्ञात्वा अस्य परमपुरुषस्य महिमानं किं महिमानं योनिम् इति महिमानं ब्रह्म इति महिमानं कर्ता इति महिमानं ईशः इति महिमानं इति रुक्मवर्णः अयं विद्याकारकं महिमानं न एतावता तद्भावापत्तिरिति न मन्तव्यं किन्तु परमं साम्यमेव इत्याशयेन आह उक्तमस्य महिमानमिति न एतावता तद्भावापत्तिः इति न मन्तव्यं तद्भावापत्तिः एतावत्पर्यन्तं नागतं कियत्पर्यन्तं यावत्पर्यन्तं तत्समानो यशः न भवति विद्वान् न भवति पुण्यपापविधवनं न भवति परमसाम्यतां न प्राप्नोति तावत्पर्यन्तं यद् अस्य महिमानं यशः न ज्ञातवान् चेत् तदानीं झटित्येव तत्साम्यापत्तिः भवति इत्यर्थः किन्तु परमं साम्यमेव यदा महिमानम् अवगतवान् तदानीम् एतस्य कृते तत्साम्यापत्तिरेव तत्साम्यापत्ति यावता नाभूत् तावता अस्य महिमानं यशः नावगतवान् इत्येव अर्थः वयं सर्वेपि कदाचित् विद्वांसः इव सर्वम् अवगत्य विद्या अत्र वर्तामहे इत्येवं रूपेण नाटकं कुर्मः परन्तु वस्तुतः वयमपि न ज्ञातवन्तः न ज्ञातुं शक्ताः ज्ञातवन्तश्चेत् मुक्ताः एव भवेम नाम तत्साम्यमेव प्राप्नुमः पुण्यपापविधवनमेव भवति निरञ्जनाः भवामः पापादिकमपगतम् अतः तस्य महिमानम् अवगतं प्राप्तम् इति चेत् साम्यापत्तिरभूत् इत्यर्थः अतः स्पष्टयति परमं साम्यमेव यदि अवगच्छति महिमानं तदानीं तद्भावापत्तिः न एतावता यावता तद्महिमानं नावगच्छति तदाह यदा पश्यते इति यद्वा इति व्याख्यानान्तरं पीठिका अस्य मन्त्रस्य कृते न केवलं वीतोशोको भवति किन्तु तेन परमात्मना सत्यकामेन सत्यसङ्कल्पेन आनन्दमयेन साम्यमापन्नो भवति इत्याशयेन आह पूर्वमन्त्रे वीतशोको भवति इत्युक्तं खलु केवलं शोक अपगमनमित्येव न तत्समानोऽपि भवति भोः यथा सः आनन्दमयः तथा एषः आनन्दप्रचुरः भवति यथा सः सत्यसङ्कल्पः तथा एषोऽपि सत्यसङ्कल्पः भवति यथा सः सत्यकामः तथा एषोऽपि सत्यकामः भवति यत् कामयते तत् सत्यं भवति नाम तत् प्राप्नोत्येव इत्यर्थः
अतः साम्यमपि आप्नोति इति आशयेन इमं मंत्रं भक्ति यदा पश्यते रुक्मवर्णं केवलं वीतशोक एव न तत्समानोऽपि भवति भोः इत्येतदर्थम् उपपादयति। अतः एतस्मिन् मुक्तिमार्गे भगवत्तत्त्वावगमने परमपुरुष अवगमने तत्साक्षात्कारे सर्वेपि तत्र भवन्तः मुमुक्षवः अध्ययनशीलाः तन्मार्गे एव भवन्तु इति सूचनार्थम् उत्साहः भवेत् खलु अस्मत्कृते तेन किं लाभः चेत् वीतिशोको भव वीतिशोकेन किं तत्समानो भवामः तत्समानेन किं तत्समानेन वयं सत्यकामाः भवामः सत्यसङ्कल्पाः भवामः परमं साम्यम् आप्नुमः भगवता सह परमसाम्यापत्तिः भवति इति चेत् तस्मात् अन्यः कः लाभः ज्येष्ठः भवेत् स एव खलु तदानीम् उत्साहपूर्णाः सन्तः मुमुक्षवः अपि परमपुरुष उपासने संसारिणः अपि परमपुरुष उपासने रताः भवेयुः प्रवृत्तिशीलाः भवेयुः मंदिरादिकं गच्छेयुः भगवद्दर्शनार्थम् उपासनादिकं कर्तुं वेदान्तादीनाम् अध्ययनादिकं कुर्युः अतः उपपादयति यदि पश्यः द्रष्टा अयं जीवः कर्तारम् अस्य सर्वस्य यदा पश्यः अयं जीवः पश्यः योग्यः जीवः द्रष्टा पश्यः इति चेत् द्रष्टुं योग्यरूपेण परमपुरुषस्य साक्षात्कारं कर्तुं योग्यरूपेण विद्यमानः जीवः कः मुमुक्षुः जीवः इत्यर्थः वैराग्यसम्पन्नः जीवः इत्यर्थः वेदान्तादि अध्ययननिरतः जीवः इत्यर्थः कथापरापारायणादिना भगवत्तत्त्व अवगमन लिप्सावान् अयं जीवः कर्तारं परमपुरुषं कस्य कर्तारम् अस्य सर्वस्य चित्रविचित्ररूपेण स्थिररसरूपेण विद्यमानस्य प्रपञ्चस्य कर्तारं परमपुरुषं ब्रह्म योनिम् आदिकारणं कीदृशं कारणम् उपादानकारणं तद्विना कार्यमेव न भवति यथा पटस्य कृते उपादानकारणं तन्तुः घटस्य कृते उपादानकारणं मृत्तिका तथा सम्पूर्णस्य प्रपञ्चस्य कृते उपादानकारणरूपेण विद्यमानः अयं परमपुरुषः अत एव सः वदति अहमेव स्वयं बहु भवामि एकोऽहं बहुस्याम् द्रष्टा यद् ब्रह्मणः एवं योनिम् उपादानकारणम् उपादानं ब्रह्मेति विशेष्यसमर्पकं योनिं ब्रह्म इति विशेष्यं तत् कीदृशं तत् विशेष्यं विशेषणविशिष्टमेव विशेष्यं तत् किं विशेषणं तत्र बृहत्वं ब्रह्मणत्वमेव विशेषणं विभुत्वम् इत्यर्थः विभुस्वरूपेण विद्यमानम् एतत् परं ब्रह्म यदा पश्यति कः पश्यः द्रष्टा पश्यति जीवः पश्यति मुमुक्षु पश्यति ईशम् ईशं पश्यति सर्वस्य ईशम् ईशितृत्वं नाम नियमनकर्तृत्वेन रूपेण इत्यर्थः रुक्मवर्णं रुक्म इत्यत् स्वर्णं स्वर्णं कीदृशं भवति यदीप्यमानं भवति आकर्षकं भवति पश्यन्तः भवामः चेत् इतोपि पश्यामः इति मतिर्भवति शुद्धं स्वच्छं सुवर्णं चेत् तस्मात् चक्षुः इतस्ततः अपि न गच्छति तमेव पश्यति तादृशप्रकाशभूयिष्ठं शुद्धं चेत् अशुद्धं चेत् तस्मात् दृष्टिः अपगच्छति शुद्धं
24 क्यारेट् तादृशं रुक्मवर्णं देदीप्यमानदिव्यविग्रहं कमनीयविग्रहं तम् इत्यर्थः। पुरुषं परमपुरुषं परमं यदा पश्येत् तदा कथं पश्येत्? योगदृष्ट्या पश्यति। यथा अहं भवन्तं पश्यन्नस्मि, यथा अहम् इदं पुस्तकं पश्यन्नस्मि, यथा इदं मोबैल् यन्त्रम् अहं पश्यन् अस्मि तथा द्रष्टुं न शक्यते। परमपुरुषस्य दर्शनं तु योगदृष्ट्या भवति। कथं भवति? योगदृष्ट्या कथं भवति? विद्युतो व्यद्युतता इति न्यमीमिषदा इत्यधिदैवतम्। केनोपनिषत् कथं भवति चेत् विद्युदिव भवति। क्षणमात्रे तदीयं दर्शनं तत्तादृशं दिव्य कमनीय मंगल विग्रह विशिष्टं दर्शनं भवति। अक्षिपटल संचार अवसरे एव तद्भवति एव, ततोप्यधिकमपि न भवति। तत् कदाचित् दृष्टं दर्शनं सततं स्मरणे भवेत्, परन्तु तत्तादृशं दर्शनं परमपुरुषस्य दिव्यमङ्गलविग्रहस्य अतः वदति योगदृष्ट्या भवति। तदा असौ विद्वान् ब्रह्मस्वरूपवित्, ब्रह्मस्वरूपं विद् ज्ञाने जानाति, वेत्ता इति वित्। अतः सः विद्वान्। विद्वान् इति चेत् अन्यं किमपि लौकिकं वस्तुजातं जानाति चेत् सः विद्वान् न, शास्त्रानुगुणं ब्रह्मतत्त्वं जानाति, अतः विद्वान्। ब्रह्मस्वरूपवित् विद्युदिव विद्यमान विद्युदस्ति खलु, तद्वत् तदवसरे तादृशं प्रकाशभूयिष्ठं परमपुरुषं दर्शनं कृतवान्, अतः विद्वान्। विद्वान् तस्य कृते साक्षात्कारः जातः, अतः पुण्यपापयोः द्वयोः विधवनं विधूननं बन्धमूलभूते सपदि एव पुण्यपापे विधूय। कथमिति चेत् अश्वैव रोमाणि। यथा अश्वः स्वकीय रोमजालम् अधिकाधिकरूपेण शरीरे विद्यमानं अत्यन्तं वेगेन शब्दपूर्वकं कम्पयित्वा रोमाणां विधवनं अधस्तात् पतनं कारयति, सुदूरं निक्षिपति, तथा अयं पुण्यपापे विधूय। एकमपि शिष्टं न भवति, तथा सर्वं दूरीकरोतु। पुण्यपापे विधूय निरञ्जनः निर्मलः भूत्वा अञ्जनरहितो भूत्वा, अञ्जनं नाम मलं, तद्रहितः दोषरहितः इत्यर्थः। दोषरहितः चेत् शुद्धः। अपेतवासनः शुद्धिः कथं चेत् वासनादिकम् अपगच्छति, कामक्रोधलोभमोहमदमात्सर्यादिकं किमपि न भवति, यावत्पर्यन्तं तस्य दर्शनं न भवति। यावता दर्शनं स्फुटं प्रस्फुटं पूर्णं च भवति तदानीं पूर्णरूपेण मदमात्सर्यादिकं सर्वम् अपगच्छति। अन्यथा कामक्रोधमदमोहादिकमपि किञ्चित् सात्विकरूपेण सत्त्वगुणमिश्ररूपेण भवत्येव। वयं कदाचित् ब्राह्मणाः साधवः अस्मासु रजोगुणः नास्ति तमोगुणः नास्ति इति भावयामः, परन्तु सत्त्वेन सह रजः मिश्रितमेव भवति, सत्त्वेन सह तमः अपि मिश्रितमेव भवति। अतः दोषरहितशुद्धसत्त्वं न भवति। शुद्धसत्त्वं तदानीमेव भवति यदा च परमपुरुषस्य दिव्यमङ्गलविग्रहविशिष्टस्य कमनीयविग्रहस्य तस्य परमपुरुषस्य साक्षात्कारः भवति, दर्शनं भवति। यदा अयं तं रुक्मवर्णं पश्यति तदा पुण्यपापे विधूय परमं साम्यं परमपुरुषेण परमेण तेन पूर्णपुरुषोत्तमेन समतामुपैति अपहतपाप्मत्वादिभिः
अतिशायितसाम्यमुपैति अपहत पाप्मा पाप्मा अपगतं जरा रजोगुणः अपगतः अतः जरापि नास्ति अपहत पाप्मा विजरो विमृत्युः मृत्युरपि नास्ति नित्यो भवति खलु एषः विजरो विमृत्युर्विशोकः अजिघत्सः अपिपासः सत्यकामः सत्यसङ्कल्पः इति उक्तरीत्या गुणाष्टकविशिष्टः परमपुरुषसमानः भवति जक्षन् क्रीडन् रममाणः भवति जक्षन् क्रीडन् जक्षन् इज्जत जोश में रहते बोलते हैं ना अपने आनंद में हाँ अपना आनंद में रहते आत्माराम परमपुरुषः आत्मा तस्य आरामे भवति वाडी वाटिकायां तदेव उद्यानं तस्य कृते भगवदुद्याननिवासी मंदिरनिवासी स एव आत्माराम भगवत वाटिकायां रममाण हम तो पुजारी स्वामी को वही बोलते भगवत वाड़ी में ही रहने वाला कोई दूसरा जगह पसंद ही नहीं होता ब्राह्मणानां सर्वेषां कृते तदेव आत्मारामाः इमे सर्वे तद्विना अन्य कथावार्तादि कार्यादिषु अन्यत्रापि तावद् रसो नास्ति यावान् रसः भगवत्कार्ये एवं रूपेण भूत्वा परमं साम्यम् उपैति इत्युक्त्या भेदस्य अनपायित्वं व्यज्यते समानतां प्राप्नोति इति चेत् सः अन्यः एव खलु स एव भवति ब्रह्मैव भवति इति नोक्तम् ब्रह्म समानो भवति अनेन ज्ञायते परमपुरुषः एवं जीवात्मानः मुक्ताः अपि परमपुरुषात् भिन्नरूपेणैव भूत्वा तस्य अनुभवं कुर्वन्ति अतः भेदः अनपायी वो भेद कभी भी नहीं जाएगा अभेद आ ही नहीं सकता नाम ब्रह्मैव भवति इति वाक्यं वर्तते चेदपि तद्वाक्यं ब्रह्म समानो भवति इत्येव अर्थं वदति लोक में भी है आ तो ब्राह्मण થઈ ગયા એવું બોલે છે તો क्या ब्राह्मण થઈ જશે नहीं ब्राह्मण समानः भवति इत्यर्थः आ तो क्षत्रिय થઈ ગયા राजा થઈ ગયા ब्राह्मणोऽयं राजा संवृत्तः इति व्यवहारः किं राजा भवितुमर्हति सः नाम राजसदृशः अभूत् नाम ऐश्वर्यादिना राजसदृश ऐश्वर्यादिकं तस्य समीपे वर्तते इति कृत्वा राजा भवति इत्येवं रूपेण वदामः स तु राजा कदापि न यतोहि जन्म तु तस्य ब्राह्मणकुले एव अभूत् सः ब्राह्मणः एव ऐश्वर्यादिवैशिष्ट्यमालोक्य वयम् एवं रूपेण व्यवहरामः एवं परमपुरुषसमानः भवति परमपुरुषः एव एषः कदापि न भवितुमर्हति अतः भेदः अनयोः जीवब्रह्मणोः अनपायी छोड़ के नहीं रह पाएगा नहीं रहेगा रहेगा ही भेद दोनों के साथ नाम एषः सेवकः एव नित्यसेवकः सः नित्यसेव्यः तेनैव आनन्दः तेनैव आत्मनि रमतुं शक्नोति यही भगवान हो गए तो उससे आनंद क्या है बाद में इनको दूसरे को ढूंढना पड़ेगा सेवकों को कदापि परमपुरुषः भवितुं नार्हति अतः एतत् अनेन भेदस्य अनपायित्वं व्यज्यते ज्ञायते स्पष्टरूपेण तत्र परिस्फुटं भवति इति दर्शयति अतः योऽयम् अभेदवादः वर्तते सः अस्मत्कृते स्वीकारार्हो नास्ति अतश्च सूत्रितं
जगद्व्यापारवर्जम् इति। अत एव वेदव्यास महर्षयः जगद्ब्रह्मसूत्रे एषः जीवः मुमुक्षुः मुक्तः परमं साम्यं प्राप्नोति, भगवत्समानः भवति, सत्यकामः भवति, सत्यसङ्कल्पः भवति, निर्जरो भवति, विमर्जुर्भवति, विशोकः भवति, अजिघत्सः भवति, अपिपासः भवति, पिपासापि न भवति, सत्यकामो भवति, सत्यसङ्कल्पोऽपि भवति। तर्हि परमसाम्यमुपैति इति चेत् भगवत्सदृशः भगवतः एव अक्षरे धाम्नि सिंहासने उपविशति वा इति चेत् सिंहासनसमीपं गत्वा तस्य सेवादिकं करोति, तन्नाधिरोहति। तदीयं सृष्टिकार्यादिकं सः न स्वीकरोति। जगद्व्यापारः यो वर्तते, जगतः व्यापारः सृष्टिस्थितिलयाः, तद्वर्जं तद्विहाय अन्यत् सर्वसमानतां एषः प्राप्नोति। क्यों लेगा ये जाके वहाँ, टेंशन का काम है। सृष्टि में होके ही इतना दुख हो गया हमें, हम वो सृष्टि का काम लेंगे तो हम तो और भी बहुत दुखी हो जाएंगे। हमें तो साक्षात् परमपुरुषस्य दर्शन सुखमेव अवाप्तव्यम्। अतः स्पष्टरूपेण उपपादयति व्यासमहर्षिः भगवान् स्वतः एव जगद्व्यापारवर्जम् अन्यत् सर्वसमानतां एषः प्राप्नोति। अतः लक्ष्मीपतित्वं न प्राप्नोति। एष एव ब्रह्म भवति, परमपुरुषः भवति चेत् लक्ष्मीपतिरपि भवति वा? तत्सर्वं नाधिगच्छति, न प्राप्नोति। अतः समानतां प्राप्नोति इत्येव अभिप्रायः। ब्रह्मैव भवति इति नार्थः। यद्यपि एवकारः तत्र वर्तते, ब्रह्मसदृशो भवति। उनको और इनको देखेंगे तो दोनों में फर्क ही नहीं दिखता है, वैसा हो जाएंगे, परंतु फर्क तो है ही। जगद्व्यापारवर्जम लक्ष्मीपतित्वादि भिन्नम, अक्षरधामाधिपत्य भिन्न भिन्नम, निखिलमपि समानतां एषः अन्यत् सर्वसमानतामपि अधिगच्छति, परन्तु परमपुरुषः एव न भवति इति तु स्पष्टरूपेण उपपादयति श्रुतिः। निरञ्जनः परमं साम्यमुपैति यदा पश्यते रुक्मवर्णं कर्तारमीशं पुरुषं ब्रह्मयोनिं तदा विद्वान् पुण्यपापे विधूय निरञ्जनः परमं साम्यमुपैति। जो भी बोलते हैं बहुत लोग गुरुरेव हरिर्भवति इत्यादि न, तत्तु सर्वथा त्याज्यं मतम्, अंगीकारार्हं नास्ति, संप्रदाय अनुबद्धं नास्ति इति स्पष्टरूपेण साक्षात् गोपालानंद मुनिः अत्र दर्शयति। अतः विरुद्ध संप्रदायादिकं यत्किमपि अस्मत्पुरतः समायाति तत् कदापि संप्रदाय विरुद्धं नालम्बनीयम्। यद्यपि तत्र आकर्षणादिकं स्यात् अन्यरीत्या, तथापि अस्माभिः आकृष्टैः सर्वथा न भाव्यम्, जाग्रतैर्भाव्यम् इति तु सूचयति इति ज्ञायते। जय श्री स्वामिनारायण।